व्यक्तित्व परिचयः के वी संपत कुमारः कर्नाटक प्रदेशस्य कलाले ग्रामे जातः अयम् विश्वस्य प्रसिद्ध संस्कृत समाचार पत्रस्य सुधर्मायाः संपादकः आसीत्। सुधर्मा समाचार पत्रस्य स्थापना तस्य पिता के एन वरदराज अय्यंगार महोदयः सप्तत्यधिक नवदशशततमे वर्षे कृतवान्। किंतु नवत्यधिक नवदशशततमे वर्षे सः दिवंगतः जातः। तदनन्तरं संपद महोदयः तथा च तस्य पत्नी विदुषी जयलक्ष्मीः तस्य समाचारपत्रस्य प्रसारणार्थं कार्यं कुरुतः स्म। एतत् समाचारपत्रं केवलं एकम् एव संस्कृत दैनिक समाचारपत्रमस्ति। प्रतिदिनं सार्ध त्रिसहस्रं एतत् समाचारपत्रस्य प्रतिनां प्रकाशनं भवति। एतस्य अंतर्जाल संस्करणम् अपि उपलब्धम् अस्ति। एकविंशत्यधिक द्विसहस्रतमे वर्षे जून मासस्य त्रिंशत् दिनांके सः कार्यालये हृदयाघातेन दिवंगतः जातः। संस्कृत भाषायाः संरक्षणे तथा च प्रसारणे तस्य महती भूमिका आसीत्। तस्मै तथा च तस्य भार्यायै भारत सर्वकारः पद्मश्री इति सम्मानेन अलंकृतवान्। संस्कृतस्य महान् विद्वान् अद्य अस्माकं मध्ये नास्ति, किन्तु तस्य आदर्शः संस्कृतभाषायाः समर्पणम् अस्माकं कृते ऊर्जायाः स्रोतः अस्ति। धन्यवादः।